आगे जय जगन्नाथ। हरि बोलो, हरि हरि बोलो, हरि हरि बोलो, हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। प्रवरधा विषया प्रवालः गच्छन्ति मूढा पदमम्बयं तद्भासयते सूर्यो वसुशाङ्को न पावकः गदगतवान् निवर्तन्ते तत्थामं परमं मम ममैनी प्रकृतिस्थानिकरसति शरीरं यदवाप्नोति यच्छवापद्यपश्यन्ति चेतसः गतं तेजो जगद्भासयतेऽखिलं तच्छन्द्रावसि जच्चाग्नतत्तेजदा हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। भावैमं पुरुषो लोके क्षरश्चाक्षर एव च क्षरस्सर्वाणि भूतानि तस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्यः परमात्मेतु धृतः यो लोकोत्रयमाविश्य विभक्तावय ईश्वर यस्मात्क्षरमतीतो अक्षरादविचोत्तमः तस्मै पुरुषोत्तम यो मामेवमसङ्गूढो जानाति पुरुषोत्तम सर्वापि भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तो मया नघ एतदबुद्ध्या बुद्धिमान् स्यात् बुद्ध्यश्च भारत ॐ गच्छन्ति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे कृष्णार्जुनसंवादे पुरुषोत्तमयोग नाम पञ्चदशोऽध्यायः। श्रीकृष्णदेवाय देवकीनन्दनाय च नन्दगोपकुमारः स्वस्ति नस्तार्क्ष्यो आविष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ हरिः ओम्।